श्रीमद्भागवतं चतुर्थस्कन्धः अद द्वाविंशोऽध्यायः 24 श्लोकम् अहिंसया पारमहंसचर्यया स्मृता मुकुन्दा चरिताख्यशीतुना यमैरकामै नियमैच्छाव्यनिन्दया निरीकया द्वन्द्वदिदिक्षया च हरेर्मुगुस्तत्परकर्णपूर गुणाभिधानेन विजृम्भमानया भक्त्याग शङ्ग सदसद्यनात्मनि शानिर्गुणे ब्रह्मणि शाञ्जसारदिगे यदारदिर्ब्रह्मणि नैष्टिके भूमा नाचार्यवाग्गानविराकरं हशा दगत्यवीदं कृतयं जीवकोशं पञ्चात्मकं योनिविभूतिदोग्निगे तक्ताशयो मुक्तसमस्ततद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्यस्वयवदानं पुरस्तात् स्वप्ने यदा पुरुषस्तत्पिनासे आत्मानं इन्द्रियार्थं च परं यदुभयोरपि सत्यासय उपादौ वै भुमान् पश्यति नान्यथा निमित्ते सति सर्वत्र जलाधापि पूरुषक आत्मानश्च परस्यापि पितां पश्यति नान्यथा इन्द्रियै विषयाकृष्टैः आक्षिप्तं ध्यायतां मनः चेतनां हरते बुद्धे स्तम्भस्थोऽयमिव क्रधात् प्रस्यत्यनुस्मृतिचित्तं ज्ञानप्रंशस्मृतिक्षये तत्रोदं कवयः प्रागुरात्मा भग्नवात्मनः नादभरतरो लोके विंशस्सातव्यविक्रमः यदद्यनस्य प्रेयस्व आत्मनः स्वव्यतिक्रमात् अर्धेन्द्रियार्धा विद्यानं सर्वार्था भक्तवो नृणाम् भ्रंशितो ज्ञानविज्ञानात् येना विशति मुख्यताम् न कुर्यात् गर्गिचित् सङ्गं तमस्तीव्रं दिदीरिक्षु धर्मार्थकाममोक्षाणां यदन्त्यविगतागकं तत्रापि मोक्ष एवार्थ आद्यन्तिकदयेष्यते त्रैवर्ग्योऽर्थो यदो नित्यं धृतान्तभयसंयुतः परे परे च ये भावा गुणव्यधिकरादनु न तेषां विद्यते क्षेमम् ईश विद्वंसिदाशिषां तत्त्वं नरेन्द्र जगतामदत्तस्तुषां च देहेन्द्रियादिषु क्षणात्मभिरावृतानां यक्षेत्रविद्दपदया कृति विश्वकाव्ये प्रत्यक्षकास्ति भगवान् समेहि चोष्मि यस्मिन्निदं सदसात्मतया विभाति माया विवेकविदुति सजीवागि बुद्धिगे तं नित्यमुक्त परिशुद्ध विबुद्ध तत्त्वं प्रत्योढकर्म प्रकृतिं प्रपद्ये यत्पादपङ्कजबलाशविलाश भक्त्या कर्माशयं कृतिद कृतयन्ति शन्तक धन्वन्नरिक्तमदयो यदभो निरुद्ध श्रोतो गणास्तमरणं भज वासुदेवं कृच्छो महानिग भवार्णवम् अप्लवेषां षड्वर्गणक्रमशुकेन तिथिरशन्ते तत्त्वं गरेर्भगवतो भजनीयमङ्घ्रिं कृत्वोडुभं व्यसनमुद्धर दुष्टरार्णम् मैत्रेयो उवाच स एव ब्रह्मपुत्रेण कुमारेणात्ममेधशा तस्यदात्मकदेशं य प्रशस्योवाच तन्नृपः राजोवाच कृतो मे अनुग्रहपूर्वं करुणा आर्धानुकम्बिना तमापादयितं ब्रह्मन् भगवन् यूयमागताः निष्पादितच्च कास्नयेन भगवद्भिर्कृणा कृणालुपिगे चादुच्छिष्टं हि मे सर्वम् आत्मना स किं दते प्राणाधारा सुधा ब्रह्मन् कृता च स परिच्यताः राज्यं पदं मकीकोश यदि सर्वं निवेदितम्